द्ताशाकुशरत्न पात्र करे दधानो हरिणील का शुको रनकमौली भूत सदा मे द्युमुखो गणेश द्युमुख गणपते नमः चूतफलपुष्पंजरी तिल मोदक सह परशुमस्तुते नमः श्री समृद्धिुत हेम पिंग सिद्धिगणपत नमः पाशा शापो पकपिथ जंबु नीलाभ्य दार्द्मी भीनाशाली गुंजक्ष सूत्रगम दधुचिष्ठनामायम गणेश पातुमेजकह उचिष्ठगणपते नमः यद्दिनेश्वररुचिं निजहस्तपद्मैः पाशाङ्कुशाभयवरान् दधतं गजास्यम् रक्तागाम्बरं सकलदुःखहरं गणेशम् ध्यायेत् प्रसन्मखिलाभरणाभिरामम् विघ्नगणपते ये पाशां कुशौ कल्पलतां विषाणं दधत् स्वशुण्डाखित बीजपुरः रक्तस्त्रिनेत्रस्तुणे द्मौलिहारो ज्वलोऽस्ति मुखो क्षिप्रगणपतये नमः पाशाङ्कुशौ कल्पलतां विषाणम् दधत् स्वशुण्डाखित क्तस्त्रिनेत्रस्तरुणेन्दु मौर्यो ज्वलो हस्ति मुखो क्षिप्र हस्तः अभयवरदहस्तः पाचदन्ता क्षमाला त्रिणि परशुदधानोमुद्गरं मोदकं च भलमधिगतसिंहः पञ्चमातङ्गवक्त्रः गणपतिरति पातु खेरम्ब नाम्ब खे गणपतये नमः बिभ्राणः शुकबीजपूरकमिळन्नाणिक्य कुम्भाङ्कुशान् पाशं कल्पलतां च खड्गविलसद्यो सुधा दुश्चर श्यासुखेण सखिता दी ये दया चांति के गौरांगो वरदान सखि तो, लक्ष्मी गणपतये नमः ஹஸ்தீந்திரமிந்தூடமருணட்சா திரிநேற்றி கதையூரச்சபாஷோர்ப்பீகிஷாணரத்னே மகணையே நம

पुशाम पुषोपकुटार दंत क्लुप्त वरांगुनीयकान इह तप्रवम कल्पतरू रथस्थं भज भवी गणेशं त्रत नमः कल खशाली कमलक्षुक चापाण दगदे कनकोज्वला गलिंग नोत करो हरितांगय दिव्या करो तू शुभ मूर्ध गणाधिपो मे ऊर्धपते नमः गाशुकुसुमुतस्तुंद्र मौनि रनुक्त स्त्रिर्वाम नो बीजपुरयान हस्ताग्र कृप्तमशाकुशरदरदो नागभ्रो विभूषो देंव पद्मासनस्थो भवतु सुखकरो भूतये करो भूताये वित्तन राजा ये नमक सिंधुरा भविष्याना नम त्रिनयनम हस्ते चपाशं गुजो विभ्राना मधुमद्गपालमनिशं साधुन्दुमौलिं भजे पुष्ट्याशिष्टतन्ध्वजाग्रकर्यो पद्मो लसत् तद्योन्याहितपाणि मातव पुष्करं वरगणपतये साक्षाच्चकर्मवर्णं च कुर्बा पाशाङ्कुशधं वदं स्वदन्तं दक्षिणे हस्ते सौवे त्वां प्रबलं तथा पुष्करे मोदकं चैव धारमनुस्मरेत् त्रयक्षतगणपतये नमः ऋतपाशाकुशकता सुदंतु शशकलित मौलिस्त्रोचनोरुण गज वदन हासुरभूषण बृहदुधर है पद्मीष्टरोसी विघपयोधर पवन करम सदस्त मे भूते क्षिप्रसादगणपतये ये, ये नमग हरिद्राभं चतुर्भागं हरिद्रवदनं प्रभुं पाशाङ्कुशधरुं देवं मोदकं दन्तमेव च भक्तादयप्रदातारं वन्दे विघ्नविनाशनं गणपतये नमः लम्बोदरं श्यामधु गणेशुठारमक्षस्रजमूर्ध्वगात्रं सलड्ढुकं दन्तमधकराभ्यां वामेतराभ्यं च दधानमीठे एकदन्तगणपतये तंताम्रफलाननाख्य बाघन विघ्न निखं नोंड्र सृष्टि दक्ष विनायक पाशाकुश स्वतंत्रताम्रफल पानाख्य बाघन विघ्न निखंतु न चोड्र दक्षो विनायक सृष्टिगणपते नमः पूरक गदादन्तेक्षुचापसुमं बिभ्राणो मणिकुम्भशालि कलशं पाशं शृणिं चाब्जकम् गौराङ्ग्या रविन्दकरया देव्या समालिङ्गितः शौणाङ्गः शुभमाता नोतु भजतामुद्दण्ड विघ्नेश्वर उद्दण्ड नमः

न्त धत्ते करेर्विघ्नराजो ढुण्डिना ममुदेस्तु नः अक्षमालां कुठारं च रत्नपात्रं स्वदन्तकं धत्ते करे करेर्विघ्नराजो ढुण्डिना ममुदेस्तु नः ढुण्डिगणपतये नमः पाशा कुश रत्न पात्र करदानो खरी नील गात्रु रत्न किूति सदा द्युमुखो गणेश द्युमुख गणपत ये श्री मतक्षिखा क्षे दधायान कथैः पाशं चामृतपूर्णकुम्भमभयं वा दया गोमुद्रापीठं स्वर्णमयादविन्दविलसत्त कर्णिकाभासुरे स्वासीनस्त्रिमुखः पलाशरुचिरो नागाननः पातु नः त्रिमुखगणपतये नाम कल्पलतामरीं च वरदं दक्षे विधत्ते करैर्वामे तामरसं च रत्नकलशं सन्मञ्जरीं चाभयम् शुण्डदण्डलसन्मृगेन्द्रवदनः शङ्खेन्द्रगौरः शुभो दिव्यद्रत्तनिभांशुको गणपतिः पायादपायात्सनः सिंहगणपतये नम योगारूढो योगपट्टाभिरामो बालार्कभश्चन्दनीलांशुकाठ्य पाशेक्षान् योगदण्डं दधामो पाया नित्यं योग विघ्नेश्वरो नः योगणपतये नमः तप्तकाञ्चनसङ्कोचाष्टास्तो महत्तनुः दीतां शतं चाक्षं दन्तं दक्षे भगङ्करैः वामे पाशं

का मुक चलता जम्बुत्क्ता शुक सदा भ्रया दुर्गा गणपति दुर्गा गणपत नम कर्ण का वहन्ंगे गौराङ्गी रत्नशोभाठ्यं दक्ष्यङ्कुश वरदानं वामे पाशं च पायसं पात्रम् लीलांशुकलसमानः पीठे पद्मारुणो तिष्ठन् सङ्कटहरणपाय सङ्कटपुगाद् नित्यम् गणपते करस्थकदलीचूतपरसेक्षुकमोदकं बालसूर्यनिपं वन्दे देवं बालगणाधिपं बालगणपतये नमः गणपते वेतालशक्तिशलकार्मुकचक्र खड्गड्वाङ्गमुद्गर यदा पाशान्त परशुद्ध